Om Jai Sri Mahagam Ganapati Namaha. Om Namo Jai Sri Ram. Slokas from Lord Sri Pattabhishekam are very effective to achieve a job or to solve any job related issues. This is like a Sanjeevani mantram. So let us try to hear these slokas from 6 to 10 today from Lord Sri Rama Pattabhishekam and learn them. The text of these slokas are given in the description below. यथाचारोपितो वृक्षो जातश्चान्तर्निवेशने महांश्च महास्कन्धः प्रशाखवान् सीर्येत पुष्पितो भूत्वा न फलानि प्रदर्शयन् तस्य नानुमभेदर्थं यस्य हेतोऽसरोप्यते एषोपमा महाबाहो त्वमर्थं वेतुमर्हसि यद्यस्मान्मनुजेन्द्र त्वं भक्तान् भृत्यान् न साधि जगदत्याभिषिक्तं त्वामनुपश्यतु सर्वतः प्रतपन्तमिवादित्यं मध्याह्ने दीप्ततेजसं तूर्यसङ्घातनिर्घोषैः काञ्चीनूपुरनिस्वनैः मधुरैर्गीतशब्दैश्च प्रतिबुध्यस्व राघव ॐ नमो जय श्रीराम.